भगवते वासुदेवाय। सप्तमस्कन्धः अथैकादशोऽध्यायः। श्रीशुक उवाच श्रुत्वेहितं साधु सभासभाजितं महात्तमाग्रण्य उरुक्रमात्मनः। युधिष्ठिरो दैत्यपतेर्मुदायुतः पप्रच्छ भूयस्तनयं स्वयंभुवः। युधिष्ठिर उवाच भगवन् श्रोतुमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुतं यत्पुमान् विन्दते परम्। भवान् प्रजापतेः साक्षादात्मजः परमेष्ठिनः सुतानां सम्मतो ब्रह्मस्तपो योगसमाधिभिः। नारायणपरा विप्रा धर्मं गुह्यं परं विदुः करुणाः साधवः शान्तास्त्वद्विधान तथा परे। नारद उवाच नत्वा भगवते जाय लोकानां धर्महेतवे वक्ष्ये सनातनं धर्मं नारायणमुखाच्छ्रुतम्। योऽवतीर्यात्मनोंसेन दाक्षायण्यां तु धर्मतः लोकानां स्वस्तयेऽध्यास्ते तपो बदरिकाश्रमे। धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतं च तद्विदां राजन् येन चात्मा प्रसीदति। सत्यं दया तपः शौचं तितिक्षेक्षा समोदमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आर्जवम्। सन्तोषः समदृक्सेवा ग्राम्येहोपरमः शनैः नृणां विपर्ययेहेक्षा मौनमात्मविमर्शनम्। अन्नाद्यादेः संविभागो भूतेभ्यश्च यथार्हतः तेष्वात्मदेवता बुद्धिः सुतरां नृषु पाण्डव। श्रवणं कीर्तनं चास्य स्मरणं महतां गतिः सेवेज्यावनतिर्दास्यं सख्यमात्मसमर्पणम्। नृणामयं परो धर्मः सर्वेषां समुदाहृतः त्रिंशल्लक्षणवान् राजन् सर्वात्मा येन तुष्यति। संस्कारा यदविच्छिन्नाः सद्विजोजो जगादयम् इज्याध्ययनदानानि विहितानि दुजन्मनां जन्मकर्मावदातानां क्रियाश्चाश्रमचोदिताः। विप्रस्याध्ययनादीनि षडन्यस्य प्रतिग्रहः राज्ञो वृत्तिः प्रजा गोप्तु रविप्राद्वाकरादिभिः। वैश्यस्तु वार्ता वृत्तिश्च नित्यं ब्रह्मकुलानुगः शूद्रस्य द्विजशुश्रूषा वृत्तिश्च स्वामिनो भवेत्। वार्ता विचित्रा शालीन यायावरशिलोञ्छनं
विप्रवृत्तिश्चतुर्धेयं श्रेयसी चोत्तरोत्तरा जघन्योनोत्तमां वृत्ति मनापदि भजेन्नरः ऋतेराजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन प्रमृतेन वा सत्यानृताभ्यां जीवेत न स्ववृत्त्या कथञ्चन ऋतमुञ्छशीलं प्रोक्तममृतं यदयाचितं मृतं तु नित्ययाचिया स्यात् प्रमृतं कर्षणं स्मृतम् सत्यानृतं तु वाणिज्यं स्ववृत्तिर्नीचसेवनं वर्जयेत्तां सदा विप्रो राजन्यश्च जुगुप्सितां सर्ववेदमयो विप्रः सर्वदेवमयो नृपः समोदमस्तपः शौचं सन्तोषः क्षान्तिरार्जवं ज्ञानं दयाच्युतात्मत्वं सत्यं च ब्रह्मलक्षणं शौर्यं वीर्यं धृतिस्तेजस्त्याग आत्मजयः क्षमा ब्रह्मण्यता प्रसादश्च रक्षा च क्षत्रलक्षणम् देवगुर्वच्युते भक्तिस्त्रिवर्गपरिपोषणम् आस्तिक्यमुद्यमो नित्यं नैपुणं वैश्यलक्षणं शूद्रस्य सन्नतिः शौचं सेवा स्वामिन्यमायया अमन्त्रयज्ञो ह्यस्तेयं सत्यं गोविप्ररक्षणं स्त्रीणां च पतिदेवानां तच्छुश्रूषानुकूलता तद्बन्धुस्वनुवृत्तिश्च नित्यं तद्व्रतधारणं सम्मार्जनोपलेपाभ्यां गृहमण्डलवर्तनैः स्वयं च मण्डिता नित्यं परिमृष्टपरिच्छदा कामैरुच्चावचैः साध्वी प्रश्रयेण दमेन च वाक्यैः सत्यैः प्रियैः प्रेम्णा काले काले भजेत् पतिं सन्तुष्टा लोलुपा दक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्ता शुचिः स्निग्धा पतिं त्वपतितं भजेत् या पतिं हरिभावेन भजेत् श्रीरिव तत्परा हर्यात्मना हरेर्लोके पत्या श्रीरिव मोदते वृत्तिः शङ्करजातीनां तत्तत्कुलकृता भवेत् अचौराणामपापानामन्त्यजान्ते वसायिनाम् प्रायः स्वभावविहितो नृणां धर्मो युगे युगे वेददृग्भिः स्मृतो राजन् प्रेत्य चेह च शर्मकृत् वृत्त्या स्वभावकृतया वर्तमानः स्वकर्मकृत् हित्वा स्वभावजं कर्म शनैर्निर्गुणतामियात् उप्यमानं मुहुक्षेत्रं स्वयं निर्वीर्यतामियात् न कल्पते पुनः सूत्यै उक्तं बीजं च नश्यति एवं कामाशयं चित्तं कामानामतिसेवया विरज्येत यथा राजन्
नाग्निवत् कामबिन्दुभिः। यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णाभिव्यञ्जकं यदन्यत्रापि दृश्येत तत्तेनैव विनिर्दिशेत्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नामैकादशोऽध्यायः। श्रीकृष्णार्पणमस्तु।